प्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा चंपलवेस्कर नमस्कारं చేయండి प्रार्थना नमस्कारान् समर्पयामि पूर्वोक्तेन विशेषण विशिष्टायाम् अस्यां शुभतिथौ सांग सपरिवार श्री सिद्धि बुद्धि समेत वरसिद्धि विनायक स्वामी देवता दिव्य लीला शांति कल्याण महोत्सवे कर्मणि చెప్పండి మమ సంకల్పిత సిద్ధి బుద్ధి సమేత వరసిద్ధి వినాయక స్వామి దేవత దివ్య లీలా శాంతి కళ్యాణ మహోత్సవే కర్మణి గృహ భూభాండ ఆత్మ ద్రవ్య స్థల పదార్థ శుద్ధ్యర్థం వృద్ధ్యర్థం శాంత్యర్థం అభ్యుదయ అర్థంచ మహాజనైః సహ స్వస్తి పుణ్యాః వచనం కరిష్యే. అక్కడ పుణ్యాః వచనం చేసి ఆ తీర్థం మీకు ఇస్తారు. అందరూ కూడా నమస్కారం చేసి చూస్తూ ఉండండి. ఓం ఇమం మే వరుణశ్రుధేహ మధ్యాజమడయ త్వామవశ్రాజకే తత్వాయామి బ్రహ్మణ వందమానస్తుదాశా ఆస్తేజమానో హవిర్భిః అహేణమానో వృణేహ బోధృషం దమాన్ ఆర్ప్రమోషీః ప్రాక్కలశే ఓం భూః వర్ణమావాహయామి ఓం భువః వర్ణమావాహయామి ఓం శువః వర్ణమావాహయామి ओं भूर्भुवस्वः वर्णमावाहयामि स्थापयामि पूजयामि तद्दक्षिणकलशे वास्तोष्पदे प्रतिजानीष्यस्मान् स्वावेशो नमीवो भवानः यद्वेमहे प्रदन्नो जुहस् प्रदन्नयेतद्विपदेशं चतुष्पदे दक्षिणकलशे ओं भूः वास्तुपुरुषमावाहयामि ओं भुवः वास्तुपुरुषमावाहयामि ओं सुवः वास्तुपुरुषमावाहयामि ओं भूर्भुवस्वः वास्तुपुरुषमावाहयामि स्थापयामि पूजयामि तदुत्तरकलशे ब्रह्मज्ञानं प्रथमं पुरस्तात् द्वितीयमतत्तृजो वेन आवह स बुद्ध्या उपमास्य विष्टाः सतशयोन्मसदस्यवः उत्तरकलशे ओं भूः ब्रह्माणमावाहयामि ओं भुवः ब्रह्माणमावाहयामि ओं शुवः ब्रह्माणमावाहयामि ओं भूर्भुवस्वः ब्रह्माणमावाहयामि स्थापयामि पूजयामि वरुणादिकलशदेवताभ्यो नमः कलशे श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः शची पुरंदराभ्यां नमः रुन्धती वशिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः ओं पुण्याहं दीर्घमायुरस्तु शिवा आपस्सन्तु सौमनस्यमस्तु अक्षतञ्जारिष्टञ्जास्तु पुण्याहं दीर्घमायुरस्तु शिवा आपस्सन्तु सौमनस्यमस्तु अक्षतञ्जारिष्टञ्जास्तु पुण्याहं दीर्घमायुरस्तु शिवा आपस्सन्तु सौमनस्यमस्तु अक्षतञ्जारिष्टञ्जास्तु अर्चत प्राच्यत प्रियमेधासो अर्चत अर्चन्तु पुत्रकावतपुर्णधृष्पत्यत अर्चत प्राच्यत गन्धद्वारान्दुराधर्षां नित्यपुष्टाङ्करीशिनीम् ईश्वरीं सर्वभूतानान्तामिहोपपये श्रियं गन्धाः पान्तु सौमङ्गल्यमस्तु आजनेते पराजने दूर्वा आरोहन्तु पुष्पणीः प्रदाश्च पुण्डरीकार्तभद्रस्य गृहाणि मे अक्षदाः पान्तु आयुष्यमस्तु पुष्पाणि पान्तु सौभाग्यमस्तु ताम्बूलानि पान्तु ऐश्वर्यमस्तु दक्षिणाः पान्तु बहुधेयञ्चास्तु श्वश्रेयसमस्तु प्रजापतेः प्रियतां शान्तिरस्तु यं कृत्वा सर्ववेदयज्ञक्रियाकरणकर्मारम्भाः शुभाः शोभनाः प्रवर्तन्ते तमहमोङ्कारमादिं कृत्वा भवद्भृणुज्ञातः पुण्यं पुण्याहं वाचयिष्ये वाच्यतां भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः श्रीरङ्गैः स्तुष्ट्वांसस्तनोभिः यसेम देवहितं यदायुः द्रविणोदा द्रविणहस्रस्य द्रविणोदा सरस्य प्रियं दतु द्रविणोदा वीरवती मिषन्नो द्रविणोदारा आसते दीर्घमायुः सविता पश्चात् सविता पुरस्तात् सवितोत्तरात् सविता धरात् आदु सविता न सुमधु सर्वदा आदिं सविता नो राजतां दीर्घमायुः नभो नभो भवति जायमानोऽन्नः आङ्गे दृशसामेत्यग्रे भागं देवेभ्यो विदधात्याजन् प्रचन्द्रमा स्थिरति दीर्घमायुः आपवन्दन्तु जीवसे दीर्घायुत्वारिवच्चसे स्वाहुदा कीर्णामन्यमानो मर्त्यं मर्चोजो हवीमि जातवेदो यशो अस्मासु देहि प्रजाभिरग्नेऽमृतत्वपश्याम् यस्मै त्वं सुकृते जातवेदवलोकमग्रे गुणवस्योनम् अश्विनपुंसपुत्रिणं वीरवन्तं गोमन्तं प्रयन्नहृदे स्वस्ति सन्त्वा सिञ्जामिरुषा प्रजामाजुर्धरं च दक्षिणकलशमादाय प्राक्कलशे किञ्चित् किञ्चिदुदकन्नयति दीर्घमायुरस्तु मनः समाधीयतां समाहितमनसस्मः प्रसीदन्तु भवन्तः प्रसन्नाः स्मः शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु स्वस्ति शिवं कर्मास्तु कर्म समृद्धिरस्तु पुत्र समृद्धिरस्तु वेद समृद्धिरस्तु शास्त्र समृद्धिरस्तु
अस्मिन् आलये धनधान्यसमृद्धिरस्तु इष्टसम्पदस्तु ऐशान्यां बहिर्देशे अरिष्टनिरसनमस्तु यत्पापं तत्प्रतिहतमस्तु अక్కడ ऐशान्यां बहिर्देशे अरिष्टनिरसनमस्तु यत्पापं तत्प्रतिहतमस्तु यच्छ्रेयस्तदस्तु शुक्राङ्गारकबुधबृहस्पतिनैश्चर राहुकेतु सोमसहितादित्यपुरोगाः सर्वे ग्रहाः पर्यन्तां तिथिकरणमुहूर्तजन्मनक्षत्रदिग्देवताः पर्यन्तां नैऋत्यां दिशि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वीतयः प्रथमकलशे शुभानि वर्धन्तां शिवार्धवः सन्तु शिवावोषधयः सन्तु शिवा वनस्पतयः सन्तु अहोरात्रे शिवे स्यातामुत्तरे शुभकर्मण्यविघ्नमस्तु उत्तरोत्तरवहरहरभिवृद्धिरस्तु उत्तरोत्तरा शुभा क्रियाः सम्पद्यन्ताम् अग्निपुरोगा विश्वे देवाः प्रियन्तां माहेश्वरी पुरोगा मातरः प्रियन्तां इन्द्रपुरोगा मृद्गणाः प्रियन्तां श्रीविष्णुपुरोगा सर्वे देवाश्च प्रियन्तां अग्निपुरोगा विश्वे देवाः प्रियन्तां माहेश्वरी पुरोगा मातरः प्रियन्तां इन्द्रपुरोगा मृद्गणाः प्रियन्तां श्रीविष्णुपुरोगा सर्वे देवाश्च प्रियन्तां आदित्यपुरोगा सर्वे ग्रहाः प्रियन्तां अशयश्चन्दाकुस्याचार्या वेदायज्ञादक्षिणाश्च प्रियन्तां ब्रह्मज ब्राह्मणाश्च प्रियन्तां ब्रह्मविष्णुमहेश्वराश्च प्रियन्तां श्रद्धामेधे प्रियतां प्रियतां भगवान् नारायणः प्रियतां भगवान् पर्जन्यः प्रियतां भगवान् स्वामी महासेनः प्रियतां भगवान् पितामहः सत्या एता आदिशः सन्तु पुण्याः कालावाच्यन्ताम् उद्गातेव शकुने सामगादिसे ब्रह्मः पुत्र इव तवनेषु जगंसति ऋषे एव वाजी शिशुमतिरपीत्या सर्वतो न शकुने भद्रमावद विश्वतो न शकुने पुण्यमावद याज्जलायति प्रत्यर्वयाद्या पुण्येव लक्ष्मीः पुण्यामेव तल्लक्ष्मीं सम्भावयति पुण्यां लक्ष्मीं संस्कुरुते यत्पुण्यन्नक्षत्रं तद्वत्कुर्वीतोपव्युषम् यदा वै सूर्य उदेति अथ नक्षत्रं नैति यावत् तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् गुरुवेदेत्कारी स्यात् पुण्याः एव गुरुते ओं तानि वा एतानि यमनक्षत्राणि यान्येव देवनक्षत्राणि तेषु गुरुवेदेत्कारी स्यात् पुण्याः एव गुरुते ओं पुण्याहं भवन्तो ब्रुवन्तु ओं पुण्याहं स्वस्तये वायुमुपप्रभामहै सोमं स्वस्ति भुवनस्य बृहस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यातो भवन्तु नः आदित्य उदरेणीयः पच्चरे वेद स्वस्त्या प्रगन्ति बुद्ध्यां स्वस्तिमभ्युद्यन्ति स्वस्त्य वेदः प्रगन्ति स्वस्तुद्यन्ति स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः सार्क्ष्योरिष्टनेमिः स्वस्ति नो बृहद्वदर्दधातु अष्टौ देवावतपः सोम्यातः चतस्रो देवीरजराश्रविष्टाः ते यज्ञं पान्तरितः परस्तादु संवत्सरेण ममृतग्व स्वस्ति దోజరపట్టండి అందరూ కూడా దోజరపు నక్షత్రి सर्वेषां भक्तजनानां सह कुटुम्बाय చెప్పండి అందరూ కూడా మహ్యం సహ కుటుంబాయ శుద్ధి వృద్ధి అభ్యుదయ కర్మణే మహాజనాను నమః కుర్వాణాయ ఆశీర్వచనం అపేక్ష మానాయ ఆయుష్మతే స్వస్తి భవంతః బ్రువంతు ఆయుష్మతే స్వస్తి అట్ట పైకి విసిరేయండి ఆయుష్మతే స్వస్తి ఓగు స్వస్తి భవంతో బ్రువంతు ఓగు స్వస్తి అర్ధ్యామస్తోమం సర్వ్యామవాజమానో మంత్రం సరథేహోపజాతం యశోనపక్వం మధుగోశ్వంతరా భూతాంశో అశ్వినోః కామమప్రాహ सर्वावृद्धिमूर्धजामेदं वै तेरसेव पुरस्तात् परिभवच्छन्दोभिर्पच्छदोक्षरैः उपरिष्टात् गाढत्र्या सर्वतोत्पादजाहं परिभूयात् सर्वावृद्धिमार्धोति सर्वावृद्धिमूर्धोति य एवं वेद अर्ध्यास्महव्यै नमसो वसद्या मित्रं देवं मित्रधेन्नोऽस्तु अनुराधानुहविषा वृद्धरन्तः शतञ्जीवेम शरदस्य वीराः त्रीणि वै देवानां वृद्धानि त्रीणि छन्दागुंसि त्रीणि सवनानि त्रय इमे लोकाः अर्ध्यामेव तद्वीर्य एषु लोकेषु प्रतिष्ठति वामदक्षिणहस्ताभ्यां दक्षिणोत्तरकलशौ युगपत् गृहीत्वा अर्धिं भवन्तो ब्रुवन्तु अर्ध्यता वृद्धिः समृद्धिः कलशाలు చూసి నమస్కారం చేయండి స్వస్తి పుణ్యాః సమృద్ధిరస్తు వర్షశత సంపూర్ణమస్తు అందరూ కూడా మమ అనుకోండి గోత్రాభివృద్ధిరస్తు పుత్రపౌత్రాభివృద్ధిరస్తు శాంతి పుష్టిస్తుష్టిశ్చాస్తు శుభకం శుభమస్తు పునరపి గోబ్రాహ్మణేభ్యः శుభం భవతు సర్వసంపదస్తు ఇష్టసంపదస్తు భగవాన్ వాస్తోష్పతిః ప్రియతామితి భవంతో బ్రువంతు భగవాన్ వాస్తోష్పతిః ప్రియతాం शुचीवो हव्यामरुतः शुचि नागुं शुचुगं हिनोम्यध्वरगुं शुचिभ्यः ऋतेन सत्यमृतसाप आयन् शुचिजन्मानः शुचिरः पावकाः अग्निशुचिव्रततमशुचिर्विप्रः शुचिः कविः शुचिरोडित आहुतः उदग्ने शुचिरस्तुपशुक्राभ्राजन्तैरते तव द्योतिगुश्चिर्चिरः एतोन्विन्द्रं स्तवामशुद्धं शुद्धेन ताम्ना
शुद्धैरुक्थैर्वा वृद्धांसं शुद्ध आशीर्वान्ममत्तु इन्द्र शुद्धो न आगहि शुद्ध शुद्धाभिरोधिभिः शुद्धो रजन्निधार्य शुद्धो ममध्ये सौम्यः इन्द्र शुद्धो हिनोर्यं शुद्धो रत्नान् जातु चे शुद्धो वृत्राणि दिग्धते शुद्धो वाजं शिशाससि ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुरते सदा तेन सहस्रधारेण पावमान्यः पुरन्तु मां राजापत्यं पवित्रं श्रुतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्य नीतिर्दहमा पुनातु सोमस्वस्यावरणः समीच्या यमो राजा प्रभुणाभिः पुनातु मा यातवेदा मूर्जरन्त्या पुनातु प्राच्यां दिशि देवार्तुजो मातरन्तां दक्षिणायां दिशि माता पितरो मातरन्तां प्रतीच्यां दिशि गृहाः पशवो मातरन्तां उदीच्यां दिश्या पवोचतजो भरत्वतजो मार्जरन्ताम् ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जरन्ताम् एतेभ्यो ब्राह्मणेभ्यो नानागोत्रेभ्यो नानानामभ्यः श्रीलक्ष्मीनारायण उमामहेश्वर आदित्यादिनवग्रहस्वरूपेभ्यः स्वस्ति पुण्याः वाचनमन्त्रजपदक्षिणां मनसोत्साहपरिमितहिरण्यं तुभ्यमहं सम्प्रददे नमः वरुणादिकलशदेवताभ्यो नमः अक्षतले मुरिट्लो कूडा यथास्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च बाय भजंत्री అల్లు తీసుకెళ్ళి వాళ్ళందరికీ జల్లి తీర్థం నమస్కారం చేసి అందరి చేత सर्वेषां भक्तजनानां संकल्पिता या चप्पंడి मम संकल्पित सिद्धि बुद्धि समेत वरसिद्धि विनायक स्वामी देवता दिव्यलीला शांति कल्याण महोत्सवे कर्मणि आदौ आदित्यादि नवग्रह इंद्रादि अष्टदिक्पालक सहित गणेशादि पंचपालक देवता आवाहन आराधन पूजां अहं करिष्ये चपंडी आदित्याय सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यश्च राहवे केतवे नमो नमः सूर्य अरिष्टेतु संप्राप्ते सूर्य पूजञ्च कारयेतु सूर्य ध्यानं प्रवक्ष्यामि मम सहकुटुम्बस्य आत्मपीड उपशान्तये ओम मा कृष्ण